नमस्ते प्रिय प्रेक्षक अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः ध्यानयोगमिति षष्ठतम अध्यायात् समुद्धृतः पञ्चमः श्लोकः अहमत्र पठामि। उद्धरेदात्मनात्मानं नात्मानमवसादयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः। अथ श्लोकस्य पदच्छेदः उद्धरेद् आत्मना आत्मानं न आत्मानं अवसादयेत् आत्मा एव हि आत्मनः बन्धुः आत्मा एव रिपुः आत्मनः। अनन्तरम् अन्वयः आत्मानम् आत्मना उद्धरेत् आत्मानं न अवसादयेत् हि आत्मनः बन्धुः आत्मा एव आत्मनः रिपुः आत्मा एव। अन्ते सारांशश्च स्वात्मानम् आत्मना उद्धरेत् आत्मनः अधःपतनं न कारयेत् यतः आत्मनः बन्धुः शत्रुश्च आत्मा एव भवतीति अस्मिन् श्लोके भगवान् कृष्णः अर्जुनं प्रति उपदिशति। धन्यवादः।